अथ 75तमः सर्गः। ततो ब्रवीन्महातेजाः सुग्रीवो वानरेश्वरः अर्थ्यम् विज्ञापयंश्चापि हनूमन्तमिदम् वचः। यतो हतः कुम्भकर्णः कुमाराश्च निषूदिताः नेदानीमुपनिर्हारम् रावणो दातुमर्हति। ये महाबलाः सन्ति लघवश्च प्लवङ्गमाः लङ्कामभिपतन्त्वाशु गृह्योल्काः प्लवगर्षभाः। ततोऽस्तम् गत आदित्ये रौद्रे तस्मिन्निशामुखे लङ्कामभिमुखाः सोल्का जग्मुस्ते प्लवगर्षभाः। उल्काहस्तैर्हरिगणैः सर्वतः समभिद्रुताः आरक्षस्था विरूपाक्षाः सहसा विप्रदुद्रुवुः। गोपुराट्टप्रतोलीषु चर्यासु विविधासु च प्रासादेषु च संहृष्टाः ससृजुस्ते हुताशनम्। तेषाम् गृहसहस्राणि ददाह हुतभुक्तदा प्रासादाः पर्वताकाराः पतन्ति धरणीतले। अगुरुर्दह्यते तत्र परम् चैव सुचन्दनम् मौक्तिकामणयः स्निग्धा वज्रम् चापि प्रवालकम्। क्षौमम् च दह्यते तत्र कौशेयम् चापि शोभनम् आविकम् विविधम् चौर्णम् काञ्चनम् भाण्डमायुधम् नानाविकृतसंस्थानम् वाजिभाण्डपरिच्छदम् गजग्रैवेयकक्ष्याश्च रथभाण्डांश्च संस्कृतान् तनुत्राणि च योधानाम् हस्त्यश्वानाम् च वर्म च खड्गाधनूंषि ज्याबाणास्तोमराङ्कुशशक्तयः रोमजम् बालजम् चर्म व्याघ्रजम् चाण्डजम् बहु मुक्तामणिविचित्रांश्च प्रासादांश्च समन्ततः विविधानस्त्रसङ्घातानग्निर्दहति तत्र वै नानाविधान् गृहांश्चित्रान् ददाह हुतभुक्तदा आवासान् राक्षसानाम् च सर्वेषाम् गृहगृध्नुनाम् हेमचित्रतनुत्राणाम् स्रग्भाण्डाम्बरधारिणाम् सीधुपानचलाक्षाणाम् मदविह्वलगामिनाम् कान्तालम्बितवस्त्राणाम् शत्रुसञ्जातमन्युनाम् गदाशूलासि हस्तानाम् खादताम् पिबतामपि शयनेषु महार्हेषु प्रसुप्तानाम् प्रियैः सह त्रस्तानाम् गच्छताम् तूर्णम् पुत्रानादाय सर्वतः तेषाम् शतसहस्राणि तदा लङ्कानिवासिनाम् अदहत्पावकस्तत्र जज्वाल च पुनः पुनः सारवन्ति महार्हाणि गम्भीरगुणवन्ति च हेमचन्द्रार्धचन्द्राणि चन्द्रशालोन्नतानि च तत्र चित्रगवाक्षाणि साधिष्ठानानि सर्वशः मणिविद्रुमचित्राणि स्पृशन्तीव दिवाकरम् क्रौञ्चबर्हिणवीणानाम् भूषणानाम् च निस्वनैः नादितान्यचलाभानि वेश्मान्यग्निर्ददाह सः ज्वलनेन परीतानि तोरणानि चकाशिरे विद्युद्भिरिव नद्धानि मेघजालानि घर्मगे ज्वलनेन परीतानि गृहाणि प्रचकाशिरे दावाग्निदीप्तानि यथा शिखराणि महागिरेः विमानेषु प्रसुप्ताश्च दह्यमाना वराङ्गनाः त्यक्ताभरणसंयोगाः हाहेत्युच्चैर्विचुक्रुषुः तत्र चाग्निपरीतानि निपेतुर्भवनान्यपि वज्रिवज्रहतानीव शिखराणि महागिरेः तानि निर्दह्यमानानि दूरतः प्रचकाशिरे हिमवच्छिखराणीव दह्यमानानि सर्वशः हर्म्याग्रैर्दह्यमानैश्च ज्वाला प्रज्वलितैरपि रात्रौ सा दृश्यते लङ्का पुष्पितैरिव किंशुकैः हस्त्यध्यक्षैर्गजैर्मुक्तैर्मुक्तैश्चतुरगैरपि बभूव लङ्कालोकान्ते भ्रान्तग्राह इवार्णवः अश्वम् मुक्तम् गजो दृष्ट्वा क्वचिद्भीतोपसर्पति भीतो भीतम् गजम् दृष्ट्वा क्वचिदश्वो निवर्तते लङ्कायाम् दह्यमानायाम् शुशुभे च महोदधिः छाया संसक्तसलिलो लोहितोद इवार्णवः सा बभूव मुहूर्तेन हरिभिर्दीपिता पुरी
लोकस्यास्य क्षये घोरे प्रदीप्तेव वसुन्धरा नारी जनस्य धूमेन व्याप्तस्योच्चैर्विनेदुषः स्वनोज्ज्वलनतप्तस्य शुश्रुवे शतयोजनम् प्रदग्धकायानपरान् राक्षसान् निर्गतान् बहिः सहसा ह्युत्पतन्ति स्म हरयोथयुजुत्सवः उद्घुष्टम् वानराणाम् च राक्षसानाम् च निस्वनम् दिशो दश समुद्रम् च पृथिवीम् च व्यनादयत् विशल्यौ च महात्मानौ तावुभौ रामलक्ष्मणौ असम्भ्रान्तौ जगृहतुस्ते उभे धनुषीवरे ततो विस्फारयामास रामश्च धनुरुत्तमम् बभूवतु मुलः शब्दो राक्षसानाम् भयावहः अशोभत तदा रामो धनुर्विस्फारयन् महत् भगवानिव सङ्क्रुद्धो भवो वेदमयम् धनुः उद्घुष्टम् वानराणाम् च राक्षसानाम् च निस्वनम् ज्याशब्दस्तावुभौ शब्दावति रामस्य शुश्रुवे वानरोद्घुष्टघोषश्च राक्षसानाम् च निस्वनः ज्याशब्दश्चापि रामस्य त्रयम् व्यापदिशो दश तस्य कार्मुकनिर्मुक्तैः शरैस्तत्पुरगोपुरम् कैलासशृङ्गप्रतिमम् विकीर्णमभवद्भुवि ततो रामशरान् दृष्ट्वा विमानेषु गृहेषु च सन्नाहो राक्षसेन्द्राणाम् तुमुलः समपद्यत तेषाम् सन्नह्यमानानाम् सिंहनादम् च कुर्वता शर्वरी राक्षसेन्द्राणाम् रौद्रीव समपद्यत आदिष्टा वानरेन्द्रास्ते सुग्रीवेण महात्मना आसन्नम् द्वारमासाद्य युध्यध्वम् च प्लवङ्गमाः यश्च वोऽपि तथम् कुर्यात् तत्र तत्राप्युपस्थितः सहन्तव्योऽभिसम्प्लुत्य राजशासनदूषकः तेषु वानरमुख्येषु दीप्तोल्कोज्ज्वलपाणिषु स्थितेषु द्वारमाश्रित्य रावणम् क्रोध आविशत् तस्य जृम्भितविक्षेपाद्व्यामिश्रावैदिशो दश रूपवानिव रुद्रस्य मन्युर्गात्रेष्वदृश्यत सकुम्भम् च निकुम्भम् च कुम्भकर्णात्मजाबुभौ प्रेषयामास सङ्क्रुद्धो राक्षसैर्बहुभिः सह यूपाक्षः शोणिताक्षश्च प्रजङ्घः कम्पनस्तथा निर्ययुः कौम्भकर्णिभ्याम् सह रावणशासनात् शशास चैव तान् सर्वान् राक्षसान् समहाबलान् राक्षसा गच्छताद्यैव सिंहनादम् च नादयन् ततस्तु चोदितास्तेन राक्षसा ज्वलितायुधाः लङ्काया निर्ययुर्वीराः प्रणदन्तः पुनः पुनः रक्षसाम् भूषणस्थाभिर्भाभिः स्वाभिश्च सर्वशः चक्रुस्ते सप्रभम् व्योमहरयश्चाग्निभिः सह तत्र ताराधिपस्याभा ताराणाम् भा तथैव च तयोराभरणाभा च ज्वलिताद्यामभासयत् चन्द्राभाभूषणाभा च ग्रहाणाम् ज्वलताम् च भा हरिराक्षससैन्यानि भ्राजयामास सर्वतः तत्र चार्धप्रदीप्तानाम् ग्रहाणाम् सागरः पुनः भाभिः संसक्तसलिलश्चलोर्मिशुशुभेधिकम् पताकाध्वजसंयुक्तमुत्तमासि परश्वथम् भीमाश्वरथमातङ्गम् नानापत्तिसमाकुलम् दीप्तशूलगदाखड्गप्रासतोमरकार्मुकम् तद्राक्षसबलम् भीमम् घोरविक्रमपौरुषम् ददृशे ज्वलितप्रासम् किङ्किणीशतनादितम् हेमजालाचितभुजम् व्यावेष्टितपरश्वथम् व्याघूर्णितमहाशस्त्रम् बाणसंसक्तकार्मुकम् गन्धमाल्यमधूत्सेकसम्मोदितमहानिलम् घोरम् शूरजनाकीर्णम् महाम्बुधरनिस्वनम् तद्दृष्ट्वा बलमायातम् राक्षसानाम् दुरासदम् सञ्चचालप्लवङ्गानाम् बलमुच्चैर्ननाद च जवेनाप्लुत्य च पुनस्तद्बलम् रक्षसाम् महत् अभ्ययात् प्रत्यरिबलम् पतङ्गा इव पावकम् तेषाम् भुजपरामर्शव्यामृष्टपरिघाशनी राक्षसानाम् बलम् श्रेष्ठम् भूयः परमशोभता
तत्रोन्मत्ता इवोत्पेतुर्हरयोऽथ युयुत्सवः तरुशैलैरभिघ्नन्तो मुष्टिभिश्च निशाचरान् तथैवापतताम् तेषाम् हरीणाम् निशितैः शरैः शिरांसि सहसा जह्रूराक्षसा भीमविक्रमाः दशनैर्हतकर्णाश्च मुष्टिभिर्भिन्नमस्तकाः शिलाप्रहारभग्नाङ्गा विचेरुस्तत्र राक्षसाः तथैवाप्यपरे तेषाम् कपीनामसिभिः शितैः प्रवरानभितो जघ्नुर्घोररूपा निशाचराः घ्नन्तमन्यम् जघानान्यः पातयन्तमपातयत् गर्हमाणम् जगर्हान्यो दशन्तमपरो दशत् देहीत्यन्यो ददात्यन्यो ददामीत्यपरः पुनः किम् क्लेशयसि तिष्ठेति तत्रान्योन्यम् बभाषिरे विप्रलम्भितशस्त्रम् च विमुक्तकवचायुधम् समुद्यतमहाप्रासम् मुष्टिशूलासि कुन्तलम् प्रावर्ततमहारौद्रम् युद्धम् वानररक्षसा वानरान् दशसप्तेति राक्षसा जघ्नुराहवे राक्षसान् दशसप्तेति वानराश्चाभ्यपातयन् विप्रलम्भितवस्त्रम् च विमुक्तकवचध्वजम् बलम् राक्षसमालम्ब्य वानराः पर्यवारयन् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 75तमः सर्गः।